श्रीपरमात्मने नमः अथ श्री श्रीगणेशाय श्री नमः गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारुभक्षणम् मासुतं शोकविनाशकारकम् नमामि विघ्नेश्वरपादपङ्कजम् श्रीपुष्पदन्त उवाच महीं न पारं ते परमविदुषो यद्यसदृशी सुतिर्ब्रह्मादीनामपि तदवसन्ना स्वयि गिरः अथा वाचस्वमतिपरिणामावधिगृह्णन् ममापेशोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च रतद्व्यावृत्यायं रतद्व्यावृत्त्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्य कतिविधगुणकस्य विषयः पदे त्वर्वाचीने पतति नमन कस्य न वचः मधुस्फीतावाच परममृतं निर्मितवत् स वा ब्रह्मन् किं वागपिसुरगुरोर्विस्मयपदं मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामित्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत्तज्जगदुदयरक्षाप्रलयकृत् त्रयीव सुव्यस्तं त्रिसृषु गुणभिन्ना सुतनुषु अभव्यानामस्मिन् नामस्मिन् विहन्तुं व्याक्रोशिं विदधत इहैके जडधियः किमेह किङ्काय स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वय्यनवसरदुःस्थोहतधियः उतर्कोऽयं मोहाय जगतः अजन्मानो लोका किमवयववन्तोऽपि जगता मधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद् भुवनजननेकपरिकरो यतो मन्दास्वां प्रत्यमरवरसंशेरतयि मे त्रयि साङ्ख्यं योगपशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदपथ्यमिति च रुचीनां वैचित्र्यादृजकुटिलनानात्पथजुषां वृणामेको गम्यस्त्वमसि पयसामरण महोक्षखट्वाङ्गं परशुरजिनं भस्मफनिनः कपालं चेति यत्तव सुरास्तां तां रुद्धिं दधति तु भवद्भ्रूप्रणिहिताम् न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो द्रव्या ध्रव्ये जगति गदति व्यस्तविषये समस्तेऽपे तस्मिन्कुरमथनतैर्विस्मितैव स्वन् जिर्हेमि त्वां न खलु ननु धृष्टा मुखरता वैश्वर्यं यत्नाद्यदु परिविरञ्चीर हरि रधा परिच्छेदुम याता वनलमनल स्कन्ध वकुशः ततो भक्ति श्रद्धा भर गुरु ग्रुणाभ्याम गिरीशय स्वयं तस्थेताभ्याम तवकि मनोवृत्तीर्ण फलति अयात्नादा पाद्य त्रिभुवनम वैरव्यतिकरम दशास्यो यद्बाहूनभृतरन कण्डूपरवशान् शिरपद्मश्रेणीरचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते श्रीपुरहरविस्फुर्जितमिदम् अमुष्य त्वत्सेवासमधिगतसारम्भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः प्रतिष्ठा त्वयासि शिशी प्रतिष्ठासी ध्रुवुपचि मुह्यतिल युद्धि सुतराम वरद परमोच्चर सती मधश्चक्रे बान पजन विधेयस्त्रिभुवन न तच्चि तस्वरी वसी न उन्नते भवति शिरसस्त्वय वनतिः अकांड ब्रह्मांड क्षयचकित देवासुर कृपा विधेयस्यासिद्यस्त्रिनयन विषं संवृतवतः सकलमाशकंठे तवन कुरुते न श्रीमहो विकारोपि श्लाघ्यो भुवन भयभंग व्यसनिनः असीध्धार्व क्वचिदि स देवासुरन निवर्तन्ते नित्यं जगति जैनो यशिखा सपश्यष्वातरसुरसधारणमू स्मर स्मर्तव्यात्मा परिभवः मही पादाता व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्यद्भुजपरिगरुग्नग्रहगणं मुहूर्दौर्दौस्थ्यं यात्यनिभृतजटा ताडिततटा ता। जगद्रक्षायै त्वं नटसि ननु वामैव विभुतां वियद्व्यापीतारागनगुमितफेनोद्गमरुचिः प्रवाहो वारां यपृषतलघुदृष्टः जगद्वीप जलधिवल तेन कृतमी त्यने धृतमयी म दिव्यं तव वपु रथक्षो नीयंता शतधृतिरगेन्द्रोधनुरथो रे चंद्राक चरण पानीशर यधक्षोस्ते कोय त्रिपुरतृणमाडंबर विधिय क्रीड़्यो न खलु परतंत्र प्रबुधिया हृष ते सहस्रं कमल बलिमादाय पदयोर यदे कोनी तस्मिन् निजमुदहर नेत्रकमलम् गतो भक्त्युद्रेक परिणतिम सवचक्र वपुषा प्रयानां रक्षायै त्रिपुरहर जागरति जगतां कृतौ सुप्ते जागरत्वमसि फलयोगे योगे कृतुमतां क्व फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसुजनः क्रिया दक्षो दक्षक्रतुपतिरधीशस्तनुभृता मृषीनामार्त्विजं शरणदसदस्यासुरगणाः क्रतुभ्रंशस्त्वत्तक्रतुफलविधानव्यसनिनो ध्रुवं कर्तुः श्रद्धा विधुरम विचाराय हिमखा प्रजानाथम नाथ प्रसभम अभिकम स्वाम दुहितरम गतम रोहित भूताम रिरमयिषु मृष्यस्य वपुषा धनुष्पानेर्यातम दिवम अपि सपत्रा कृतममुम त्रसंतम तेद्यापि त्यजति ते न मृगव्याधरभसः स्वलावन्याशंसा धुतुषम्नाय तृणवत्लुष्टम दृष्ट्वा पुरमथन पुष्पयुधमी यदि देवी यमनिरतहाटना दवईती मध््दाबत वरद मुग्धाुवत शमश्वा क्रीड़ा स्मरहर पिशाचा सहचरा शिता भस्मलेपश्रगपि नृकरोटी पर अमंगल्यम शीलम तव भवतु नाम एव अखिलम तथापि स्मर्तृणाम वरद परम मंगलमसि मन प्रत्यक्षिते सविधम वधायात मरुतः प्रभुश प्रमद सलिलोत्संगित दृशः यदा लोक्याल्हादम् हृदय निमज्जामृतमये

नकाराद्यैर्वर्णैस्त्रिभिते धामध्वनिभिर्वरुन्धानमनुभिः समस्तं व्यस्त्वं त्वां शरणदगृणात्योमिति पदं भवोरुद्रपशुपतिरथोग्रसहमहां तथा भीमेषानाविति यदभिधानाष्टकमिदम् अमुष्मिं प्रत्येकं प्रविचरति देव ्यायास्मै नाम्ने प्रणहित नमस्योऽस्मि भवते नमो नेधिष्ठाय प्रियदवदभिष्ठाय च नमो नमः क्षोधिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयभीष्ठाय च नमो नमः सर्वस्मैते तदिदमिति सर्वाय च नमः बहलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखक सूद्रृक्तौ मृडाय नमो नमः प्रमसी पदे गुन्ने शिवाय नमो कृषि परिणति चेत क्लेशववश्यं क्वचेद क्व तव गुण सीमो लघिनी शुद्धि चकितमंदी मं भक्तिराधा वाक्य वाक्यपुष्पोप असितगिरिसमं कज्जलं सिन्धुपात्रे सुरतरुवर् शाखालेखनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं न याति असुरसुरमुनीन्द्रैरर्चितः ग्रथितगुणमहहीनो निर्गुन सेकलगन वरिष्ठपुष्पदंताधानो ऋचिलमघुवृत्ते स्त्रेतकार हर हणव्यम हर धुर्जटे स्त्रोत्रेत पठति पर शुद्धचिपुमा सभवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायु पुत्रवान् की दीक्षादानं तपस् तीर्थं ज्ञानं यागादिकाक्रियाः महिन्नस्तोपाठस्य सनाम नारहं किशोरशिं आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितं अनोपम्यं मनोहारी शिवमेश्वरवर्णनं महेशाना परोदेवं महिन्नोना परास्तुतिः अघोरान्ना परो मन्त्रो नास्ति तत्त्वं कुसुमदशन नामा सर्वगन्धर्वराजः शिशुशिधरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमका स्तवनमिदमकार्षी दिव्यदिव्यं महिम्नः सुरोवरमुनिपूज्यं स्वर्गमोक्षैकहेतुम् पठति यदि मनुष्यप्राञ्जलिर्नन्यचेताः व्रजति शिवसमीपं किन्नरैः स्तूयमानः व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदमोघं पुष्पदन्तप्रणीतं श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण कंठस्थितेन पतितेन समाहितेन सुप्रीनितो भवति भूतपतिर्महेशः इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयता मे सदा शिव यदक्षर पदम भ्रष्ट मात्रहीनं च भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर प्रसीद परमेश्वर प्रसीद परमेश्वर ॐ पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः ंडलि वरदा हरि विठ्ठल श्री ज्ञानदेव तुकाराम पंडरीनाथ भगवान की जय मऊली ज्ञानेश्वर महाराज की जय जगद्गु तुकार महाराज की जय जोग महाराज की जय अमृतेश्वर भगवान की जय सदगुरु रघुनाथ महाराज की जय सब संतन की जय